എല്ലാവർക്കും നമസ്കാരം ആറ്റുകാലമ്മയുടെ അഷ്ടോത്തര ശതനാമാവലിയാണ് ഇന്നിവിടെ പറയുന്നത് ആറ്റുകാലമ്മയുടെ അഷ്ടോത്തരം ജപിച്ചാൽ ഉടനെ ഫലം ലഭിക്കുമെന്നാണ് ഭക്തരുടെ അനുഭവം അഭീഷ്ടസിദ്ധിക്കും മനഃശാന്തി ലഭിക്കാനും ആറ്റുകാലമ്മയുടെ നൂറ്റെട്ട് നാമങ്ങൾ നിത്യവും ജപിക്കുക ആറ്റുകാലമ്മ അഷ്ടോത്തര ശതനാമാവലി आटुकालम्बिकायै नमः ॐ देव्यै नमः ॐ देवासुरनमस्कृतायै नमः ॐ दिव्यकारुण्यपीयूषवर्षिण्यै नमः ॐ देवदाधिपायै नमः ॐ देवाधिदेवदैतायै नमः ॐ देवालयनिवासिन्यै नमः ॐ देहेश्वर्यै नमः ॐ देशकालरहिताय नमः ॐ रत्नभूषिदायै नमः ॐ रघोगुहाविहरणरसिकायै नमः ॐ रसरूपिण्यै नमः ॐ राजीवलोचनाय नमः ॐ राजमराळगमनाय नमः ॐ शुभायै नमः ॐ शुभोदर्कक्रियानेत्रय नमः ॐ शुद्धान्तकरणस्थिताय नमः ॐ शुचिस्मिताय नमः ॐ सदाशिवगिरिप्रधाननिपुणायै नमः ॐ सत्त्वसाराय नमः ॐ सदा देवीसेविदां क्रीसरोरुहायै नमः ॐ सत्यलोके गिरां देव्यै नमः ॐ कैलासे सर्वमङ्गलायै नमः ॐ वैकुण्ठे पद्मनिलयायै नमः ॐ सच्चिदानन्दरूपिण्यै नमः ॐ सर्वसत्त्वेषु शक्तित्रयात्मिकायै नमः ॐ आगमसंस्तुताय नमः ॐ मन्त्रतन्त्रात्मिकायै नमः सर्वेन्द्रचैतन्यदायिन्य तपस्वि लोकानां तपसे नमा ॐ कीर्तिमदां कीर्त्यये नमा ॐ ओजस्विनां तेजसे नमा ॐ मतिमदां मत्यये नमा ॐ ज्ञानिनां ज्ञानाय नमा धनाय नमः ॐ अक्षराणाम् अकाराय नमः ॐ धृतिमतां धृत्यै नमा ॐ धर्मस्वरूपिण्यै नमः ॐ सर्वकर्मणां फलदायिन्यै नमः ॐ किल्यापगा किळ्याभगातीरवासपरितृप्तहृदन्धराय नमः ॐ विद्यादिराजा हृद्रं गलास्य लीलाविधायिन्यै नमः ॐ निर्माय भक्तिसंवृद्धायै नमः ॐ भक्तानामभयप्रदायै नमः ॐ अघमर्षणमन्त्रादिदेवतायै नमः ॐ कामवर्षिण्यै नमः ॐ अनादीनवचित्तानां चिन्दामणये नमः ॐ अनीश्वराय नमः ॐ सर्वभूतानामीश्वर्यै नमः

ॐ अबलाजनोपनीतशर्करानप्रियाशयायै नमः ॐ भूतप्रेतपिशाजातिबाधारण्य उदाशनायै नमः ॐ दुःस्वप्नदुःखशमन्यै नमः ॐ दुर्निमित्तनिवारण्यै नमः ॐ गृहदोषप्रमथिन्यै नमः ॐ दुराग्रहघनानिलायै कूडस्थायै नमः ॐ कूडरहितायै नमः ॐ कुडिलस्निग्धकुन्दलायै नमः ॐ कूडभत्राहिदव्याळवैनधेयप्रभाविन्यै नमः ॐ अष्टैश्वर्यवधे नमः ॐ पुंसामिष्टपूर्तफलप्रदायै अनन्तपुरमध्यस्थाय नमः ॐ पद्मनाभसहोदर्यै नमः ॐ कृत्तिकापुण्यनक्षत्रसुभृदाबोधिचन्द्रिकायै नमः ॐ श्रीचक्रमध्यनिलयाय नमः ॐ लोकचक्रप्रवर्तकायै नमः ॐ मायातीतायै नमः ॐ मायिन्यै नमः ॐ मायामोहविनाशिन्यै नमः ॐ मन्दयन्यै ॐ मन्दहासधबलीकृतदिग्मुखायै नमः ॐ हिन्दुसूर्याग्नियनाय नमः ॐ परमार्थस्वरूपिण्यै नमः ॐ त्रैवेद्यायै नमः ॐ त्रिकालज्ञानाय नमः ॐ तौर्यत्रिकधृधादराय नमः ॐ आर्तलोकपरित्राणदत्तचित्ताय नमः ॐ प्रहर्षिण्यै नमः ॐकारमणिहर्म्यस्तायै नमः ॐ सुधान्धुविहारिण्यै नमः ॐ पुरुषिकायै नमः ॐ अज्ञेयमहिमोचयायै नमः ॐ सहस्रारसरोजादमधुधारायै नमः ॐ मनसिन्यै नमः ॐ षड्भावरहितायै नमः ॐ षष्ट्यै नमः ॐ षडैश्वर्यविलासिन्यै नमः ॐ चतुरास्याय नमः ॐ चतुर्भद्रसाधिकायै नमः ॐ सज्जनादृदायै नमः ॐ जगदम्बायै नमः ॐ जगद्रुपायै नमः ॐ जनिदुःखापहारिण्यै नमः ॐ आबदुन्मूलनचरणाय नमः ॐ सम्बद्धग्रपदस्थिताय गुणातीतायै गुणमय्यै नमः ॐ कृन्मोहद्वान्दचित्प्रभावै नमः ॐ स्वामिन्यै नमः ॐ सर्वसङ्कल्पकल्पद्रवे नमः ॐ हमलायै नमः ॐ अजिताय नमः ॐ मुल्लुवेहमहाध्यक्षप्रत्यक्षीकृतविग्रहाय नमः ॐ समस्तजगदीजुषां कैवल्यसुखसन्धात्रये नमः